जय जय शंक्यों नम हरि ओं स्वस्तिश्रीमदिभूम्डलालस्िशत्कोटिदेवता श्री महादेवी श्रीमहादेवी श्री श्रीहस्तिगिरीनाथ साक्षात्कारपरमाधिष्ठान सत्यव्रतनामाङ्गित दिव्यक्षेत्रे शारदामठसिताना अतुलितसुधारसमाधुर्यकमलासनकामिनि धम्मिल्लसंफुल्ल मल्लिका मालिका निश्यन्तमगरम् सौवस्तिकवाङ्निकुम्भ विजृम्भणानन्ददुन्तिलितमनीषिमण्डलानाम् अनवरदाद्वैतविद्याविनोदरसिकानां निरन्तरालङ्कृतीकृतशान्तिदान्तिभूम्नां सकलभुवनचक्रप्रतिष्ठापकश्रीचक्रप्रतिष्ठाविख्यादयशोऽलङ्कृतानां निखिलपाषण्डशण्डकण्टकोत्पाटनेन विशदीकृतवेदवेदान्तमार्ग षण्मदप्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंसपरिव्राजकाचार्यवर्य श्रीजगद्गुरु श्रीमच्छङ्करभगवत्पादाचार्याणाम् अधिष्ठाने सिंहासनाभिषिक्त श्रीमच्छन्द्रशेखरेन्द्रसरस्वतीसंयमीन्द्राणाम् अन्ते वासिवर्य श्रीमच्चयेन्द्रसरस्वती श्रीपादानाम् तदन्ते वासिवर्य श्रीमच्छङ्करविजयेन्द्रसरस्वती श्रीपादानाञ्च च चरणनलिनयोः सप्रश्रयं साञ्जलिबन्धं च नमस्कुर्मः श्रीशङ्कराचार्यलघुनामावलिः ॐ अष्टवर्षचतुर्वेदिने नमो नमः ॐ द्वादशाखिलशास्त्रविदे नमो नमः ॐ सर्वलोकख्यातशीलाय नमो नमः ॐ प्रस्थानत्रयभाष्यकृते नमो नमः ॐ पद्मपादादिसच्छिष्याय नमो नमः ॐ पाषण्ड्वान्तभास्कराय नमो नमः ॐ अद्वैतस्थापनाचार्याय नमो नमः ॐ द्वैतादिद्विपकेसरिणे नमो नमः ॐ व्यासनन्दितसिद्धान्ताय नमो नमः ॐ वादनिर्जितमण्डनाय नमो नमः ॐ षण्मदस्थापनाचार्याय नमो नमः ॐ षड्गुणैश्वर्यमण्डिताय नमो नमः ॐ सर्वलोकानुग्रहकृते नमो नमः ॐ सर्वज्ञत्वादिभूषणाय नमो नमः ॐ श्रुतिस्मृतिपुराणार्थाय नमो नमः ॐ श्रुत्येकशरणप्रियाय नमो नमः ॐ सकृत्स्मरणसन्तुष्टाय नमो नमः ॐ शरणागतवत्सलाय नमो नमः ॐ निर्व्याजकरुणामूर्तये नमो नमः ॐ निरहं नमो नमः ॐ संशान्तभक्तहृत्तापाय नमो नमः

पिहितामराङ्गलङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपाम् शिवाम् मीराक्षीम् प्रणतोऽस्मि सन्ततमहम् कालुण्यवाराम् निधिम् मुक्ताहाररसक्रीडरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् शिञ्जन्नूपिरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् सर्वाभीष्टफलप्रदाम् गिरिसुदाम् वाणीरमासेविताम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कहरुण्यवारां निधिं श्रीः विद्यां शिवभावभागनिलयां श्रीङ्कारमन्द्रोज्ज्वलां श्रीचक्राङ्गितबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छमुखविग्रराजरणीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कहरुण्यवारान्निधिं श्रीमत्सुन्दरनायकीं भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाडम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कहरुण्यवारान्निधिं नानायोगिमुनीन्द्रहिर्निवसतीं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रीयुगलां नारायणेनार्चिताम् नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्तनमहं कहरुण्यवारान्निधिं मीनाक्षी पञ्चरत्नं स्तोत्रं सम्पूर्णं धूपं विशुद्धविज्ञानघनं शुचिहार्दं तपोनुदं दयासिन्धुं लोकबन्धुं शङ्करं नौमि सद्गुरुम् श्रीशङ्करभगवत्पादेभ्यो नमः धूपमाग्रापयामि दीपं शङ्करं भगवत्पादं परहंसन् जगद्गुरुं षण्मतस्थापकं स्तौमि शान्तम् अद्वैतबोधकम् श्रीशङ्करभगवत्पादेभ्यो नमः दीपं दर्शयामि नैवेद्यम् अन्नम् चतुर्विधम् स्वादु पयोदधिघृतम् तथा नानाव्यञ्जनशोबाढ्यम् नैवेद्यम् प्रतिगृह्यता श्रीशङ्करभगवत्पादेभ्यो नमो नमः महानैवेद्यम् निवेदयामि नैवेद्यानन्तरम् आचमनीयम् समर्पयामि अमृतपानीयम् समर्पयामि कर्पूरहारति चन्द्रादित्यौ च धरणिः विद्युत् अग्निस्त्वमेव च त्वमेव सर्वज्योतींषी भजनीराजनं प्रभो श्रीशङ्करभगवत्पादेभ्यो नमो नमः कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि हरिः ओम् विधिताखखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भव शङ्कर देशिकमे शरणम् करुणावरुणालय पालय मां रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशि कमे भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वरजीवविवेकविदं भवशङ्करदेशि शरणम् भव एव भवानिति मे नितरां समजायतचेतसि कौतुकिता मम वारयमोहमहाजलधिं भवशङ्करदेशिकमेशरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे कमे शरणम् जगदीमवितुं कलिताकृतयो कृतयो विचरन्ति महामहसच्छलतः अहि मां गुरो भवशङ्करदेशिकमे शरणम् गुरुपुङ्गवपुङ्गवकेतन ते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्वनिधे भवशङ्करदेशिकमे शरणम् विदिता मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो धृतमेव विधेहि कृपां सहजां भव शङ्करदेशि कमे शरणम् भव शरणं भव शङ्करदेशि शरणम्